नारायण भगवान नमः श्री स्तोत्र गोविंद नाम, नाम संगीतनम् गोविंदा गोविंदा श्री गणेश शारदा गुरुभ्यो नमः अगजानन पद्मार्कम गजाननम मगनिषं अनेक तं तं भक्तानां एक तं तं वभास्मिके श्री महागणपतये नमः पुरवे सर्वलोकानां विषजे पवरोहिनां नितये सर्वविद्यानां श्रीदक्षिणामूर्ते नमः सद्गुरुशरनारविन्दाभ्यां नमः पीताम्बरं करविराजितशङ्खशक्रं हौमूर्की सरसिजं करुणा समुद्रं राधासहायम् अतिसुन्दरमन्दहासं वादालये शमनिशं प्रिरि नारायणा

ीव इति प्रधां तदक महेशे सेवादिगदश्रियोन्नौ चिरं किल त्वद्विमुखा भटे लतां शिराभगायां किल दौ मदोत्तदौ सुराभगायद्बहुयौ वदावृतौ विवासौ केलिवरौ सनारदय भवत्परैकप्रवणो निरैषद दिया प्रिया प्रिया लोक मुबातवासं पुरो निरिश्या विमदांत चेजसो यमो बबद बक्यु चित्ते चित्ते, चित्ते मुनीर मुनीर जगव शांति मृते कुदुषुकं युवा युवा मावाक्तवु कव कवु चिरं हरि निरिश्या रपदं समाप्नुतं

तदैव ला निरेदुषा महात्मिषाय क्षय्येन दक्षणात् गोविन्द अबाजिगोविन्दभवानैः यान्यभक्तो क्रमाद् भवन्तमेतौ खलु रुद्रसेवकौ मुनिप्रसादाद् भवतं व्रणानौ कलुभक्तिमुक्त माम् सदस्त रुद्गारण प्रगम प्रगम् विसंपादिहि गोवमन्दले विलङ्घि निलनुगी तत्वजननी मुगेशिना व्यमोक्षिनं ते विमोक्षदह मही रुहोर्मत्य दगोदार्बहा हरे प्रभावा दवरिक्ष गोदुणाम इदि प्रवाणै गमितो गृहं మస్తే yeah, नलकूबरा मोक्षा मोक्षादि मोक्षाब्धि रागम् मुधा सुरौघैस्तमुदारसम्मुदैः उदीर्य दामोदर इत्यभिष्टुतः मृदु दुरस्वैरमलूखले लगन् अदूरतो कुबेरसूनुर्नलकुबराभिधः पयो परो मणिग्रीव इति प्रतां गतः महेशसेवाधिगतस्तियोन्मदौ चिरं किल त्वद्विमुखावखेलतां सुरापगाया किलथो मदोत्कटौ सुरापगायाद्बहुयौवताव्रथौ निवाससौखेलिपरौ सनारदः भवत्पदैकप्रवणो निरीक्षत भिया प्रिया लोकमुपात्तवाससं पुरो निरीक्षापि मधान्दचेतसो इमो भवद्भक्त्युपशान्ति सिद्धये मुनिर्जगौ शान्तिमृते कुतः सुखम् युवाम् अवाप्तौ ककुभात्मतां चिरम् हरिं निरीक्षात पदं स्वमाप्नुतम् इतीरिति हितिरितौ तौ भवदीक्षणस्पृहां गतौ व्रजान्ते ककुभौ बभूवतुः अतन्द्रमिन्द्रध्रुवयुगं तथाविधं समेयुषामन्तरगामिना त्वया तिरायितो लुखलह्रोदनिर्दुतौ तिराय जीर्णौ परिपातितौ तरु अबाजिशाखि द्वितयं यदा त्वया तदैव तद्गर्भ तलान्निरेयुषा महात्विषा यक्षयुगेन तत्क्षणात् अबाजिगोविन्दभवानपिस्तवैः इहान्यभक्तोऽपि रमेष्यति क्रमाद् भवन्तमेतौ खलु रुद्रसेवकौ मुनिप्रसादाद्भवदङ्घ्रिमागतौ गतौ, गतौ मृणानौ खलु भक्तिमुत्तमां ततस्तरोद्धारणधारणारव प्रकम्पि सम्पातिनि गोपमण्डले विलज्जितत्वज्जननीमुकेक्षिणा व्यमोक्षिनन्देन भवान् विमोक्षदः महीरोर्मध्यगतो भदात्पको हरे भवा प्रभावाद् अपरीक्षिताधुना इति ब्रुमाणैर्गमितो गृहं भवान् मरुत्पुरादीश्वर पाहि मां गदात् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द हरिः ओम्